ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनन्ये वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैक्यरूपिण्यै ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मुरलीचरण वेणुगोपाल दत्तात्रेय नमः। आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघवे केतवे नमः। आदित्यादि नवग्रहानुकूल प्रसाद बल सिद्धिरस्तु तदस्तु। ओम नवग्रहाय नमः। ओम नवग्रहाय नमः। ओम नवग्रहाय नमः। नवग्रह शरणागति स्तोत्रम्। सहस्रनयनः सूर्यो रविः केचरनायकः सप्ताश्ववाहनो देवो दिनेशः शरणं मम। तुहिनां सुशशाङ्कश्च शिवशेखरमण्डनः ओषधीशस्तमोहर्ता राकेशः शरणं मम। मोहोग्रो महतां वन्द्यो महाभयनिवारकः महिषोऽनर्महातेजा मङ्गलं शरणं मम। अभीप्सितार्धतः पूरः सौम्य सौम्यफलप्रदः ईतवस्त्रधरः पुण्यः सोमजः शरणं मम। धर्मसंरक्षकश्रेष्ठः सुधर्माधिपतिर्द्विजः सर्वशास्त्रविपश्चिच्च देवेज्यः शरणं मम। समस्तदोषविच्छेदी कविकर्मविशारदः सर्वाज्ञः करुणासिन्धो दैत्येज्यः शरणं मम। अज्रायुधधरः काकवाहनो वाञ्छितार्धदः क्रूरदोष्टर्यमभ्राता रविजः शरणं मम। संहितेयोर्धकायश्च सर्पाकारः शुभङ्करः तमोरूपो विशालाच्च असुरः शरणं मम। दक्षिणाभिमुखप्रीतः शुभो जैमिनिगोत्रजः शतरूपः सदाराध्यः सुकेतुः शरणं मम। आदित्यादिनवग्रहानुकूलप्रसादफलसिद्धिरस्तु तथास्तु। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनेभ्यश्च राघवे केतवे नमः। ॐ नवग्रहदेवतायै नमः। ॐ नवग्रहदेवतायै नमः। नवग्रहमङ्गलस्तोत्रम्। भास्वान् काश्यपगोत्रजो ऋणरुचिः सिंहाधिपोर्कस्वरो गुर्विन्द्योश्च कुजस्य मित्रमचिरस्वामी शुभः प्रामुखः शत्रुर्भार्गवसौरयोः प्रियकुजः कालिङ्गदेशाधिपो मध्ये वर्तुलपूर्वदिग्दिनकरः कुर्यात् सदा मङ्गलम्। चन्द्रः कर्कटप्रभुः हितनिभश्चात्रेयगोत्रोद्भवः चात्रेयश्चतुरश्रवारुणमुखो काकोडुपश्रीतगुः षट्सप्ताग्निदशैकशोभनफलो गौरिर्बुधार्कौ प्रियौ स्वामी यामुनजश्च पर्णसमिदः कुर्यात् सदा मङ्गलम्। भौमो दक्षिणदिक्त्रिकोणयमदिग्विन्द्येश्वरखाधिरः स्वामी वृश्चिकमेषयोस्तु सुगुरुश्चार्कस्य शेषौहृदः ज्ञो सौहृद ज्ञो हरिः षट्त्रिफलप्रदश्च वसुधास्कन्दौ क्रमाद्देवते भारद्वाजकुलोद्बहो अरुगो अरुण रुचिः कुर्यात् सदा मङ्गलं। सौम्यपेत उदङ्मुखः अमिदपामार्गो त्रिगोत्रोद्भवो बाणेशानदिशः सुहृद्रविसुतः शान्तं शान्तसुतः शीतगोः कन्यायुग्मपतिर्दशाष्टचतुरः सन्नेत्रगः शोभनो विष्णोर्देव्यधिदेवते मगतपः कुर्यात् सदा मङ्गलम्।
शीतोऽस्वस्थमेच्छसेन्दुजनितश्चापो चापाधिपो मीनपः पूर्येन्दोक्षितिजा प्रिया बुधसितौ शत्रौ समाच्छापरे सप्तद्वे नवपञ्चमे शुभकरः कुर्यात् सदा मङ्गलम् शुक्रो भार्गवगोत्रजस्यतरुचिः पूर्वं मुखः पूर्वदिक् पाञ्चालो वृषपस्तुलाधिप महाराष्ट्राधिपौदुम्बरः इन्द्राणी मघवा बुधश्च रविजो मित्रार्कचन्द्रावरे षष्ठाकाशविवर्जितो भृगुसुतः कुर्यात् सदा मङ्गलम् मान्दः कृष्णनिभः सपक्षि पश्चिममुखः पौराष्ट्रपस्कास्यभि स्वामीनक्र सुकुम्भयोर्बुधसितौ मित्रौ कुजेन्दोद्विषौ स्थानं पश्चिमदिक् प्रजापतियमौ देवौ धनुर्धारकः भर्तृंस्तः शुभकृच्छनीरविसुतः कुर्यात् सदा मङ्गलम् राहु सिंहलदेशपोऽपि सतमः कृष्णाङ्गशूर्पासनो यः पैटेन स गोत्रसम्भव समेद्धोर्वो मुखात् दक्षिणः यः सर्पः पशुदैवतोऽखिलगतः सूर्यग्रहे छादकः कर्तृस्तः शुभकृत्य सिंहकसुतः कुर्यात् सदा मङ्गलम् एतज्जैमिनि गोत्रजः कुशसमिद्वायव्यकोणस्थितः चक्राङ्कध्वजलाञ्छनो हि भगवान् यो दक्षिणाशामुखाः ब्रह्मा वै चैव तु चित्रगुप्तपतिमान् प्रीत्यादिदेवः सदा क्षत्रियस्तः शुभकृच्च भरपते कुर्यात् सदा मङ्गलम् ॐ नवग्रह मंगलस्तोत्रम संपूर्णं लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ओम शांति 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 आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघवे केतवे नमः जपाकं संकाशं काश्यपेयं महाद्युतिं समोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् दधिशङ्कुतुषाराभं क्षीरोदार्णवसम्भवं नमामि शैशनं सोमं शम्भोर्मूढभूषणं धरणीगर्भसम्भूतं विद्युत्काञ्चनसन्निभं कुमारं सत्यस्तञ्च मङ्गलं प्रणमाम्यहम् प्रेङ्गुलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोके च तं नमामि बृहस्पतिं विमुकुन्दमलानामं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रघुपुत्रमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चिरमर्धकायं महावीर्यं चन्द्रादित्यविवर्धनं जिह्मिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशे पुष्पसङ्काशं तारकाग्रमस्तकं रौद्रं रौद्रात्मकोङ्घोरं तं केतुं प्रणमाम्यहम् आदित्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघवे केतवेमादित्यादिनवग्रहानुकूलप्रसादफलसिद्धिरस्तु तथास्तु।